म्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मोक्षीयमा मृता ॐ श्रीगणेशाय नमः ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शाम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः नमः ॐ नीललोहिताय नमः ॐ शकराय नमः ॐ शूलपाणये नमः ॐ खवाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भावाय नमः ॐ शर्वाय नमः त्रिलोकेशाय नमः ॐ सिदिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कोमारिये नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ लताक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ओम परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटधाराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ भृशाङ्काय नमः ॐ वृषभारुधाय नमः ॐ भस्मोद्लितविग्रहाय नमः ॐ शाम्प्रियाय नमः ॐ स्वरामाय नमः ॐ त्रयमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हवीषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चभक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतुषे नमः ॐ दुर्दर्शाय नमः ॐ गिरिशाय नमः ॐ अनाघाय नमः भुजङ्गभूषणाय नमः ॐ भार्गाय नमः ॐ गिरिधन्वने नमः ॐ गिरिप्रियाय नमः ॐ कृतिवासे नमः ॐ पुरारतये नमः भगवते नमः ॐ प्रमथधीपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सुष्मतान्वे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुर्वे नमः ॐ व्योमकेशाय नमः ॐ महासेनाजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थाणवे नमः ॐ अहिर्बुद्धन्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनिकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्परश्वे नमः ॐ अजयाय नमः ॐ पाश्विमोचिकाय नमः ॐ हृदयाय नमः ॐ पशुपतये नमः ॐ दिवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरे नमः ॐ पुष्पदन्तभीदे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वराहराय नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः ॐ नमः शिवाय शि अष्टोत्तरशतनाम अष्टोत्तरशतनामस्तोत्रम् शाय नमः शिवो महेश्वरहः शम्भुः पिनाकी शशिशेखरः वामदेवविरूपाक्षः कपर्दिनिललोहितः शूलपाणिश्च कटवाङ्गी विष्णुवल्लभः अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः सर्वस्त्रिलोकेशः सितिकण्ठः शिवाप्रियः उग्रकपालकामारीरन्दिकासूरशुदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमःपरशुहस्तश्च मृगपाणिर्झटादरः कैलासवासिकवची कठोरस्त्रिपुरान्तकः वृषाङ्गी वृषभारूढोपस्मोद्वल्लितविग्रहः व्रुश सामप्रियः स्वरमया स्त्रये मूर्तिरनिश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः अविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो, गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृतिवासाः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापि जगद्गुरुः व्योमकेशो महासेना जनकश्चारुविक्रमः रुद्रो भूतपतिस्थानुर। दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः कणपरसूर्जहपाश विमोचनः मृडः पशुरपति देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाद्वहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात अपवर्गप्रवदो नन्तस्तारकः परमेश्वरः तारकः परमेश्वरः इति श्रीशिवाष्टोत्तरशतनामस्तोत्रम्